तुंगकोचलेन त्रयजुगतां स्मेरमुखीं वरदां कुशपाशभीति करं प्रभजे भुवनेशे ॐ ऋषिर्वाच दिव्याहत तत्र महासुरेन्द्रे चन्द्रासुरावह्नि पूर्वमास्तां कात्यायनितोषु भूरिष्ठलाभात् विकासि वगत्राब्ज विकासिता देवी प्रपन्नाति हरे प्रसीद प्रसीद माता जगत किलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमेश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महेश्वरूपेण यतः स्थितासि औपंस्वरूप स्थितया दाप्यायते कृष्ण मलंघवीर्ये त्वं वैष्णवी शक्ति रमन्तवीर्या विश्वस्य वेदां परिमासि माया सम्माहितं देवी समस्तमेत त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्ता स्तवदेवी भेदः श्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमं भवेत् रात्रिस्तुतिस्तव्या परात्परोक्ते सर्वभूतायुधा देवी स्वर्गमुक्ति प्रदायिनी त्वं स्तुतास्तुते कामा भवन्तु परमुक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गप्रवर्तिते देवी नारायणी नमस्तुते कलाकष्टादिरूपेण परिणाम प्रदायिनी विश्वसौ परतो सत्ये नारायणे नमस्तुते सर्वमंगलमंगले शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणे नमस्तुते सृष्टिस्थिति विनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणे नमस्तुते शरणागत दिनार्थ परित्राणपरायणे सर्वस्यार्थ देवी नारायणी नमस्तुते हंसदुत्त विमानस्ते ब्रह्माणि रूपधारिणी ओ संभा देवी नारायणी नमस्तुते त्रिशूलातुंगहिधरे महापुरुषभवाहिनी महेश्वरी स्वरूपेण नारायणी नमस्तुते मयूराकुट्टकृते महाशक्तिधरे नभे कौमारी रूपसंस्थाने नारायणी नमस्तुते शङ्खचक्रगदासंगो गृहीत परमायुधे प्रसीदा वैष्णवी रूपे नारायणी नमस्तुते गृहीतग्रमहाचक्रे मोदक्षदूतवसुन्धरे महापरहार्पणे शिवे नारायणी नमस्तुते नृसिंहार्पणेन्द्रेण हन्तुदैत्यन्तुर्जने त्रैलोक्यत्राणसहिते नारायणी नमस्तुते कीर्तिगिरि महामते सहस्रनयनोदये पुत्रप्राण हरिचन्द्री नारायणी नमस्तुते शिवरूपे स्वरूपेण हतदैत्यो महाबले वररूपे महाराधे नारायणी नमस्तुते दंष्टाकराळवदने शिरोमालाविभूषणे चामुण्डे मुण्डमथने नारायणी नमस्तुते लक्ष्मीलज्जे महाविद्ये हृदे पुष्टिसुदे ध्रुवे महारत्ने महाविद्ये नारायणी नमस्तुते मेघसरस्वती वरे बुद्धिवाप्रवीतामसे वेदेन्द्रकृषिदेशे नारायणी नमस्तुते सर्वस्वरूपे सर्वसे सर्वशक्तिसमन्विते भयवस्त्रैनो देवी दुर्गे देवी नमस्तुते एतत्तेव दर्शन्यां लोचनं त्रैभूषितं पात्नः सर्वभेदेभ्यः कात्यायनी नमस्तुते योडाकरामतीव्रं मशेषा सुरसूदनं त्रिशूलं पातनभिदे भद्रकाली नमस्तुते हेनस्ति जगदंसि श्रीना कृतधातुभव सर्वन्तापतनु देवी पापभ्येन सुदानीव असुरासुरसबन्धो चर्चितस्ते करजुलः शिवाय खड्ग भवतो चण्डिके त्वन्नदावयः रोगामशेषान् अहंसि तुष्टा रोष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणां त्वामाश्रिताया श्रूयतां प्रियन्ति ते
तत्कृतं तत्कथनं तु अद्य धर्मं तु सन्देवी महासुराणां रूपेरनैके बहुधात्ममूर्ति कृतम्बिके तत् प्रकरोति कन्यां विद्यासु शस्त्रेषु विवेकदीपे स्वदेशु वाक्येषु च गातु धन्या